यस्य चैतन्यमात्रेण स्फुरन्ति स्वयमेव हि राजच्युतर्विधा पुंसां भावयेतं महेश्वरम् वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि बालानां सुखबोधाय पाणिनीयमते नियते प्रेमिकेन्द्रेण शब्दरूपनिरूपणम् अजन्त नपुंसकलिंग शब्दाः सूच्यन्ते कृष्णगानं शुचिस्वादु सर्वमङ्गलकर्तृ च ब्राह्मणैश्च जनैरन्यैः कर्तव्यं नित्यकर्मवत् नाम संकीर्तन परात्मकं भवति इदं पद्यं सर्वैरपि जनैः कृष्णगानं कर्तव्यं नित्यकर्मवत् नित्यकर्माणि यथा सन्ध्यावन्दनानि भवन्ति तानि यथा अस्माभिः नित्यं क्रियमाणानि भवन्ति तथैव कृष्णगानमपि नाम संकीर्तनमपि नित्यं करणीयम् इति शास्त्रविधिः कृष्णगानं कीदृशं गानं कृष्णविषयकं गानं कृष्णनाम संकीर्तनं तत् शुचि भवति शुद्धं भवति स्वादु कीर् नाम कीर्त्यमाणे एव नाम उच्चार्यमाणे एव स्वादु स्वादु इत्युक्तौ सुष्ठु भवति स्वादु स्वादु पदे पदे इति भवति भागवते तथैव स्वादु सर्वमङ्गलकर्तृ प्रयोजनं च भवत्येव सर्वाणां मङ्गलानां कर्तृ गानशब्दस्य विशेषणत्वात् ऋकारान्त नपुंसकलिङ्गशब्दः सर्वमङ्गलकर्तृ च ब्राह्मणैश्च ब्राह्मणैः इत्युक्तौ तत्र नाम ब्राह्मणवाची यः जातिशब्दः नाम ब्राह्मणजातिस्थाः एव कुर्वन्तु वा इति चेत् न जनैः अन्यैः सर्वेषां जनानां कृष्णनाम संकीर्तने अधिकारो भवति तत्र जातिभेदो वा वर्णभेदो वा स्त्रीपुरुषभेदो वा न कोऽपि भेदो वर्तते तारतम्यं च नास्ति केवलं मनुष्यसामान्येन नाम संकीर्तनं कर्तुं शक्यम् अमूकलोकसुलभः इत्युक्तम् मूकत्वं नास्ति चेत् तर्हि सर्वेषाम् अधिकारः अस्ति भगवन्नाम संकीर्तने अत एव जनैः जनाः इत्युक्तौ जननं ये प्राप्नुवन्ति ते एव जनाः जायन्ते खलु अत एव जननसामान्यम् इत्युक्तम् भगवन्नाम स्वामी बोधेन्द्राचार्यैरपि स्वकीयेषु नामसिद्धान्तग्रन्थेषु अयं विषयः बहुधा प्रतिपादितः तत्र कः अधिकारी इत्युक्तौ सर्वेपि अधिकारिणः नामसङ्कीर्तने विशिष्य ब्राह्मणाः एव तत्रापि वेदवेदान्तपारगाः एव इति यथा शास्त्रे नाम शास्त्राध्ययने वेदान्तश्रवणे यथा अधिकारिणः निर्णीताः तथा न ब्राह्मणैश्च जनैरन्यैः कर्तव्यं नित्यकर्मवत् श्लोकस्य अयमेव भावार्थः नामसङ्कीर्तनपरात्मकः भावकर्म निमित्तक यत् य ठक् यक् अन् अण् वुञि छ प्रत्ययान्ताश्च शब्दाः नपुंसके भवन्ति यथा हसनं शयितं शुक्लत्वं शौक्ल्यं स्तेयं सख्यं कापेयम् आधिपत्यम् औष्ट्यं द्वैहायणं पितापुत्रकम् अच्छावाकीयम् इत्यादयः अकारान्तः गानशब्दः इकारान्तः शुचिशब्दः उकारान्तः स्वादुशब्दः ऋकारान्तः कर्तृशब्दः अस्तु यथा अजन्त स्त्रीलिंग प्रकरणे यथा प्रायशः स्त्री प्रत्ययाः केचन अत्र सङ्गृहीताः आसन् अजन्त स्त्रीलिंग प्रकरणे तथैव अत्रापि
नपुंसकलिङ्गेऽपि केचन प्रत्ययाः अत्र सङ्गृहीताः। एते प्रत्ययाः प्रायशः नपुंसके एव भवन्ति, अतः तेषां सङ्ग्रहणम् अत्र कृतम् आचार्यवर्यैः। भावकर्मनिमित्तक यत् नाम धातुपुस्तके एव भावकर्मणोः इति भवति खलु। भावकर्मार्थप्रकरणम् इति किञ्चन प्रकरणं भवति व्याकरणे। अष्टाध्याय्यां भावकर्मप्रकरणं भावकर्मार्थप्रकरणं तद्धितप्रकरणे इदम् अन्यतमम्। तत्र भावः नाम कः, कर्म नाम किमिति वयं जानीमः इत्यहं मन्ये। भावे प्रयोगः, यत्र भावः प्रोच्यते तदेव भावः नाम स एव अर्थः। तत्र इतोपि नाम विचाराः बहवः सन्ति। अस्तु, प्रकृतिजन्य बोधे प्रकारो भावः इति सिद्धान्तकौमुदीकारैः तस्य भावः त्वतलौ इत्यस्मिन् सूत्रे एवं व्याख्यातम्। प्रकृतिजन्य बोधे प्रकारो भावः। अतः भावः इत्युक्तौ द्वेधा प्रकारः दृश्यते। गोत्वं घटत्वम् इत्यादि विषये तत्र तस्य विशेषणं येन अस्माभिः ज्ञायते तदेव भावः इति एकः प्रकारः। यत्र भाव एव भावार्थः यत्र उच्यते, हसनम् इत्यादि स्थलेषु भूयते, हास्यते इत्यादि स्थलेषु यत्र भाव एव प्रोच्यते तदपि भावः इत्युच्यते। कर्म इत्युक्तौ कर्तुः ईप्सिततमं कर्म इत्यनेन कर्म एव गृह्यते। अतः भावकर्मार्थप्रकरणम् इति किञ्चन प्रकरणं। तत्र केचन प्रत्ययाः पठिताः सन्ति, ते एव अत्र क्रमेण अत्र उपन्यस्यमानाः भवन्ति। भावकर्मनिमित्तक यत् इति प्रत्ययः अत्र उदाहरणे प्रदत्तं। स्थेयम् इति किञ्चन पदं भवति खलु, स्थेयम् इति। स्तेन चौर्ये इति धातोः निष्पन्नम् इदं पदम्। स्तेनात् यत् नलोपश्च इति सूत्रं भवति। स्तेनात् यत् नलोपश्च, स्तेनात् यत् नलोपश्च। क्षणं तिष्ठताम्, अहं सिद्धान्तकौमुदीं स्वीकरिष्यामि। स्तेनात् यत् अत्र स्थेयं चौर्यम् इत्यर्थः। स्थेयम् इत्युक्तौ कः आशयः? स्तेन चौर्ये इत्यनेन चौर्यम् इत्यर्थः भवति। उचितं वा? स्तेनात् यत् नलोपश्च इति। स्तेनात् इत्युक्तौ स्तेन इत्यस्मात् धातोः अथवा स्तेन इति शब्दात् षष्ट्यन्तात् सर्वत्र यतोहि भावः इत्युच्यते, अतः स्तेन इत्यस्मात् शब्दात् षष्ट्यन्तात् भावे कर्मणि च अर्थे यत् स्यात् इति सूत्रस्य अर्थः। कः सूत्रस्य अर्थः? स्तेनात् इत्युक्तौ स्तेन शब्दात् षष्ट्यन्तात् स्तेनस्य, स्तेनम् इति शब्दः, तस्य षष्ट्यन्तः स्तेनस्य इति भवेत्। तस्मात् षष्ट्यन्तात् स्तेन शब्दात् भावः एवं कर्म, अर्थात् भावे कर्मणि। स्तेन यति इति स्तेनं, षष्ट्यन्ते स्तेनस्य, भावे एवं कर्मणि च अर्थे। स्तेन शब्दस्य यथा भावार्थः अथवा कर्मार्थः वा प्रोच्यते, तादृशे अर्थे यत् स्यात्, यत् इति कश्चन प्रत्ययः भावकर्मार्थप्रकरणे विहितः कश्चन प्रत्ययः, सः प्रत्ययः भवति यत् स्यात् इति सूत्रस्य आशयः। नलोपश्च इति अन्यः अंशः अपि अस्मिन् सूत्रे उक्तः, परन्तु तमंशं त्यजन्तु।
स्तेन शब्दात् स्तेयम् इति रूपसिद्धिः। स्तेनम् इति यदिदमासीत् तत् स्तेयम् इति अधुना एवम् आगतं। तत् कथं? यकारः स्तूयते नलोपस्य इत्यनेन नकारोपः तावदेव। नलोपः इत्युक्तौ स्तेन शब्दे विद्यमानः नकारः लुप्यते। लुप्यते इत्युक्तौ नाशः इति न। अत्र न इति सङ्घातग्रहणम् इत्युक्तम् अयम् अंशः नाम अतीव विस्तृतः एवं विचारितश्च व्याख्याने। अस्तु, एतावता अलम्। स्तेन इति स्थिते स्तेन शब्दात् षष्ट्यन्तात् भावे कर्मणि च अर्थे यत् स्यात् इत्यनेन स्तेनात् यत् नलोपस्य इत्यनेन नकारे लुप्ते यत् प्रत्ययः तत्र विधीयते। अनेन स्तेयम् इति रूपसिद्धिः। अन्ते श्रूयमाणः अम् इति कश्चन प्रत्ययः सः नपुंसकलिङ्गविधायकः प्रत्ययः सः। अतः अम् इति नपुंसकलिङ्गे गानं ज्ञानं हा एवमेव खलु भवति। अतः अम् इति श्रूयते। अतः यत् इति प्रत्ययः अनेनैव सिद्ध्यति, अनेन सूत्रेण सिद्ध्यति। तदनन्तरं किमुक्तं? य इति कश्चन प्रत्ययः। सख्युर्यः इति सूत्रम्। किमिदं सूत्रं? सख्युर्यः। सख्युर्यः इत्यत्र पुनः सख्युः भावः कर्म वा सख्यम्। सखा कश्चन अस्ति, तस्य भावो वा कर्म वा सख्यम्। तेन क्रियमाणं कर्म सख्यम् इत्येव वक्तुं शक्यते। तस्य भावः नाम कश्चन भावः तेन अस्माकम् उपरि प्रदर्श्यते खलु, अत एव भावः इत्युच्यते। सख्युः भावो वा कर्म वा सख्यम्। तत्र सखी शब्दात् पुनः षष्ट्यन्तात् भावे कर्मणि अर्थे यः इति कश्चन प्रत्ययः सः स्यात् इति। सखी शब्दात् षष्ट्यन्तात् भावकर्मणोः यस्यात् अनेन सख्यम् इति सिद्ध्यति। सख्यम् इति उदाहृतं। स्थेयशब्दात् अनन्तरं सख्यम् इति शब्दः भवति। यूयमेव पश्यत। अतः सख्यमिति शब्दः अत्र उदाहृतः। अयं सख्यमिति अन्ते यः नाम सखिम् इत्येव खलु प्रातिपदिकरूपम् औपदेशिकं रूपं तथैव खलु सखिशब्दस्य। यकारः कथम् उपात्तः अत्र? अनेनैव सूत्रेण। अतः अन्ते स्थेयशब्देपि यकारः श्रूयते, सख्यशब्देपि यकारः अन्ते श्रूयते। तथापि सख्यम् इत्यस्मिन् शब्देपि यकारः श्रूयते। परन्तु स्थेयशब्दे विद्यमानः यकारः यत्प्रत्ययात् सम्पन्नः, सख्यशब्दात् निष्पन्नः अयं यकारः यः अन्ते श्रूयते सः सख्युर्यः इत्यनेन सः सञ्जातः। अतः अनयोर्मध्ये वैलक्षण्यं वर्तते। तत् कथं ज्ञायते? तद् व्याख्यानकारैरेव तद् ज्ञाप्यते। वयम् एतत् सर्वं ज्ञातुं प्रभवामः यदि नाम समग्रं नाम अष्टाध्यायी शास्त्रम् अस्माभिः पठितं तर्हि तत्र वयं प्रक्रियां जानीमः। प्रक्रिया ज्ञाने सति अस्माकं एते सर्वेपि विषयाः स्पष्टी भवेयुः। तत्र न कोऽपि क्लेशः। अस्तु, अतः स्थेयम् इति शब्दः स्तेनात् तत्सूत्रं किं मया पठितं? स्तेनात् यत् नलोपश्च इत्यनेन सम्पन्नं रूपनिष्पत्तिः तथैव आगता। सख्यम् इति शब्दः सख्युर्यः इत्यनेन निष्पन्नः। अनेन सूत्रेण सख्युर्यः इत्यनेन सखी शब्दात् षष्ट्यन्तात् भावकर्मणोः यस्यात् इति सूत्रस्य अर्थः। अत एव सख्यम् इति सिद्ध्यति। तदनन्तरं ठक् इति कश्चन प्रत्ययः। ठक् नाम बहवः प्रत्ययाः सन्ति व्याकरणे। केचन प्रत्ययाः शब्दे एव श्रूयमाणाः भवेयुः। नाम शब्दे एव तेषां स्वरूपं वयं ज्ञातुं प्रभवामः। उदाहरणार्थम् अत्र स्थेयम् इत्यत्र यत् इति अस्मात् नाम अस्य प्रत्ययस्य योगेनैव स्थेयम् इति सिद्ध्यति इत्यत्र स्थेयम् इत्यत्र यकारः श्रूयते खलु, तकारस्य हलन्त्यत्वात् सः लुप्यते इति अनेन ज्ञायते। यकारः श्रूयते, परन्तु केचन प्रत्ययाः तथैव अश्रूयमाणाः भवेयुः। नाम शब्दे सः प्रत्ययः भवति वा न वा इति चेत् भवत्येव, परन्तु केचन प्रत्ययाः अन्तर्हिताः भवेयुः, केचन अनन्तर्हिताः भवेयुः। व्याख्यानकारः एवं वार्तिककारः एवं सूत्रकारः
यथैव अवदत् तथैव अस्माभिः भाव्यम्। ढक् इति कश्चन प्रत्ययः। कपि ज्ञात्योर्ढक् इति सूत्रम्। किमिदं सूत्रम्? ज्ञात्योः ढक् इति सूत्रम्। कपि ज्ञात्योः ढक् नाम कः अर्थः? कपि इति शब्दात् ज्ञाति इति शब्दाच्च भावकर्मणोः ढक् स्यात् इति सूत्रस्य अर्थः। अयमेव अर्थः। अत्र कापेयम् इति भवति खलु। कापेयम् इति भवति। कपेः भावः, कपेः कर्म वा कापेयम् इत्युच्यते। कपिः इत्युक्तौ कः जानन्ति वा? वानरः। वानरः। सम्यक्। तस्य भावः कापेयम् इत्यपि वक्तुं शक्यते, अथवा तस्य कर्म वा कापेयम् इत्यपि वक्तुं शक्यते। नाम वानरेण किञ्चन कर्म क्रियते चेत् तत् कापेयं कर्म, कापेयं कर्म भवता प्रदर्शितम्। रामायणे बहुधा, नाम अस्य शब्दस्य प्रयोगः बहुधा दरीदृश्यते श्रीमद् रामायणे। कच्चिन्न खलु कापेयी इति भवति खलु, कच्चिन्न खलु कापेयी इति भवति। तत्र नाम समग्रं श्लोकम् अधुना नाहं स्मरामि। रामायणे तथा भवति, कच्चिन्न खलु कापेयी इति भवति। चलचित्रता सुन्दरकाण्डे भवति इति मन्ये अयं श्लोकः। तत्र विशेषणत्वात् कापेयी इत्यागतं, परन्तु कापेयम् इति शब्दः सर्वदा नपुंसके एव भवति। ढक् इति प्रत्ययेन, ढक् इत्युक्तौ तत्र ढकारः ककारः इत्यादि शब्दानां श्रवणं न भवति खलु, न श्रूयते खलु कापेयम् इत्यत्र। यतोहि अयं ढक् प्रत्ययः अस्मिन्नेव शब्दे अन्तर्हितः भवति। अतएव कपेः भावः कपेः कर्म वा कापेयम् इत्युच्यते। कपि ज्ञात्योः, ज्ञातिः, ज्ञातेः भावः ज्ञातेः कर्म वा ज्ञातेयम्। अत्र कापेयम् इत्येव स्वीकृतम्, ज्ञातेयम् इति न। अतः ढक् इति प्रत्ययः कापेयम्, ढक् इति प्रत्ययस्य उदाहरणं कापेयम् इत्ययं शब्दः। यत् प्रत्ययस्य उदाहरणं भवति स्तेयम्। य इत्युक्तौ यः, यः सख्युर्यः इति सूत्रे यः यः प्रत्ययः प्रयुक्तः, यः प्रत्ययः प्रयुक्तः तस्य उदाहरणं भवति सख्यम् इति। कापेयम् इति धक् प्रत्ययस्य उदाहरणं। तदनन्तरं यक् इति कश्चन प्रत्ययः, पुनः यकार एव, यकार एव भवति। पत्यन्त पुरोहितादिभ्यः यक् इति सूत्रम्। पत्यन्त पुरोहितादिभ्यः यक्, पत्यन्त पुरोहितादिभ्यः यक् इत्युक्तौ कः अर्थः? पति शब्दः येषां शब्दानाम् अन्ते भवति तेभ्यः शब्देभ्यः इत्यर्थः। पति शब्दः, पति इति कश्चन शब्दः, पतिः, पतिपदयः इति वदामः खलु, सः शब्दः येषां शब्दानाम् अन्ते भवति ते सर्वेपि शब्दाः पत्यन्त इत्यनेन प्रत्याहृताः। पुरोहितादिभ्यः, अथवा अर्थात् पत्यन्तेभ्यः शब्देभ्यः पुरोहितादिभ्यश्च शब्देभ्यः षष्ट्यन्तेभ्यः। अत्र पञ्चम्यार्थे षष्ठी प्रयुक्ता। किमर्थं नाम सर्वत्र भावकर्मणोः इत्युक्ते सखिशब्दात् षष्ट्यन्तात् भावे कर्मणि इत्युक्तम्, अथवा षष्ट्यन्तस्य सखिशब्दस्य भावे कर्मणि इत्यनेन नाम षष्ठी एव खलु विहिता। किमर्थं पञ्चम्यां तेषां प्रयोगः अधुना क्रियते इत्युक्तौ पञ्चम्यार्थे षष्ठी प्रयुज्यते सर्वत्र। यद्यपि पञ्चमी विभक्तिरेव अत्र प्रयुक्ता, तथापि षष्ट्यर्थ एव, षष्ठी विभक्तेः यः अर्थः स एव ग्राह्यः। पत्यन्तेभ्यः पुरोहितादिभ्यश्च षष्ट्यन्तेभ्यः शब्देभ्यः
भावकर्मणोः यक् स्यात् इति सूत्रस्य अर्थः। सेनापतिः, सेनायाः पतिः सेनापतिः, सेनापतेर्भावः सेनापतेः कर्म वा सैनापत्यम्। सैनापत्यं च राज्यं च सर्वं शास्त्रविदर्हति। श्रीमद्भागवते चतुर्थस्कन्धे भवति। पुरोहितादिभ्यः पौरोहित्यं पौरोहित्यं विगर्हयन् भागवते भवति। पौरोहित्यं, पुरोहितः नाम कः? अग्निमीहळे पुरोहितं यज्ञस्य देववृत्तिः। पुरोहितशब्दः अग्नेरपि विशेषणत्वेन विहितः वेदे। पुरोहितः नाम सामान्यतया पुरोहितः इत्युक्तौ वयम् एवं जानीमः, यः वैदिकः कश्चन अस्ति, सः अस्माकं गृहम् आगत्य वैदिककर्माणि गृह्यानि सर्वाण्यपि कर्माणि यः कारयति स एव पुरोहितः। सोऽपि पुरोहित एव। यतोहि नाम पुरतः स्थित्वा अस्माकं हितम् आचरति इत्यनेन पुरोहितः इत्यपि वक्तुं शक्यते। वैदिककर्माणां कारकः पुरोहितः इत्यपि वक्तुं शक्यते। पुरोहितशब्दः अस्माकं ज्ञातपूर्व एव। अतः तस्य भावः, तस्य कर्म वा पौरोहित्यम् इत्युच्यते। वैदिकं कर्म तदेव पौरोहित्यम् इत्यपि वक्तुं शक्यते। राज्यं राजास्ये इति अयं गणसूत्रम्, इदं गणसूत्रं भवति। यदा अयं राजन् शब्दः असमासे भवति तदा सः राजन् शब्दः यकं लभते इत्यनेन राज्ञः भावः कर्म वा राज्यं, राज्यम् इत्युच्यते खलु। तदपि अनेनैव सूत्रेण सिद्ध्यति। अत्र सैनापत्यम् इति नास्ति, पौरोहित्यम् इत्यपि नास्ति, परन्तु यक् प्रत्ययः प्रयुक्तः, यक् प्रत्ययः अत्र प्रदर्शितः, तस्य उदाहरणं नाम उदाहरणेषु अत्र बहूनि उदाहरणानि प्रदत्तानि। तेषु किम् उदाहरणं भवितुमर्हति इत्युक्तौ अन्येन सूत्रेणैव तद् उदाहरणं वक्तुं शक्यते। अत्र आधिपत्यम् इति अस्ति खलु, तदेव यक् प्रत्यय वा? आधिपत्यं तत्रैव आधिपत्यम् इत्युक्तौ तत्र यक् प्रत्ययस्य तत्र बाधकं सूत्रम् इति मन्ये। तद् पूर्वमेव मया दृष्टं क्षणम्। आधिपत्यं, यतोहि पत्यन्तशब्दः नाम आदौ मया यदुक्तं पति शब्दः येषां शब्दानाम् अन्ते भवति ते शब्दाः अत्र नाम तेभ्यः शब्देभ्यः अत्र भावे कर्मणि च अर्थे यक् स्यात् इत्युक्तं। तर्हि आधिपत्यम् इति यदुदाहरणं दत्तं, पतिशब्दः अन्ते भवति अतः आधिपत्यम् इत्यपि अस्माभिः एवं चिन्त्यते, परन्तु आधिपत्यं तथैव न सिद्ध्यति। आधिपत्यम् इति शब्दान्ते श्यन् प्रत्ययः भवति, न तु यक् प्रत्ययः। यतोहि पतिशब्दः अन्ते भवति इत्यनेन तत्र समासः मध्ये अपेक्षते। अधिपतिः, अधिपतेः इदम् आधिपत्यम्, अधिपतेः भावः वा आधिपत्यम् इत्युच्यमाने तत्र गुणवचन ब्राह्मणादिभ्यः कर्मणि च इति अपरं सूत्रम्। अनेनैव आधिपत्यम् इति सिद्ध्यति। गुणवचन ब्राह्मणादिभ्यः कर्मणि च इति सूत्रेण आधिपत्यम् इति रूपसिद्धिः। श्यन् प्रत्ययः अन्ते श्रूयते। आधिपत्यम् इत्यत्र न तु यक् प्रत्ययः अपि तु श्यन् प्रत्ययः। यतोहि पतिशब्दः अत्र उपात्तः, अत एव अस्माकं भ्रमो भवेत्। आधिपत्यम् इत्यत्र अन्ते पतिशब्दः श्रूयते, अतः पत्यन्त पुरोहितादिभ्यः यक् इत्यनेन को नाम आधिपत्यम् इति किमर्थं न सिद्ध्येत् इति चिन्ता भवेत्। अतः श्यन् प्रत्ययः अधिपति श्यन् इति स्थिते आधिपत्यम् इति रूपसिद्धिः। षण् प्रत्यय विधायकं सूत्रम् अपरं भवति, तत् सूत्रं गुणवचन ब्राह्मणादिभ्यः कर्मणि च इत्यनेन षण् प्रत्ययः विधीयते। अतः आधिपत्यम् अन्येन सूत्रेण विधीयते, परन्तु यगपि यक् प्रत्ययः अपि तत्र भवति इति आशयः। आदौ अधिपति इत्यत्र पत्यन्तपुरोहितादिभ्यो यक् इति अस्य सूत्रस्य
प्रवृत्तिमनु पुनः गुणवचन ब्राह्मणादिभ्यः कर्मणि च इत्यनेन तद्बाधित्वा शन् प्रत्ययः तत्र विधीयते। नाम बाधासूत्रम् इत्युच्यते, बाधकं भवति। नाम अन्येन सूत्रेण उपात्तं विधिम् अन्यत् सूत्रं बाधेत कदाचित्। अतएव यक् प्रत्ययः तदर्थमेव सैनापत्यम् इत्यस्य साम्यं भवति आधिपत्यम् इति इदं पदं। यक् भवति तथापि अनेन सूत्रेण यक् तत्र बाध्यते, यक् प्रत्ययः तत्र बाध्यते। गुणवचन ब्राह्मणादिभ्यः कर्मणि च इति सूत्रेण यकं बाधित्वा आधिपत्यम् इत्यत्र श्यन् प्रत्ययः तत्र विधीयते। अतः अन्ते श्यन् एव श्रूयते, परन्तु पुनः यकारः एव श्रूयते। अत एव अस्माकं भ्रमः। सेनापत्यम् इत्यत्र अन्ते यकारः, मकारोत्तरवर्ति यकारः, आधिपत्यम् इत्यत्र यकारः, परन्तु अत्र यक् प्रत्ययः प्रयुक्तो वा अथवा श्यन् प्रत्ययः प्रयुक्तो वा इति तु सूत्रकाराणामेव वचनम् अस्माकं प्रमाणम्। तदाधारेणेव सर्वम् अस्माभिः ज्ञातव्यम्। अतः यङ् यक् इत्यागतम्। तदनन्तरम् अण् इति भवति। आधिपत्यं, जाड्यं, मौढ्यम् इत्यादयः बहवः शब्दाः नाम श्यन् प्रत्ययान्ताः एव। ब्राह्मण्यम् इति वदामः खलु, ब्राह्मण्यं ब्रह्मणो भावः कर्म वा ब्राह्मण्यम्। अण् इति कश्चन प्रत्ययः, अण् इति भवति वा? सः कथं सिद्ध्यति? प्राणभृज्जातिवयो वचनोद्गात्रादिभ्योऽन्यन् गात्रादिभ्योऽन्ति सूत्रम्। प्राणिभृत् जाति वयो वचन उद्गात्रादिभ्यः अन् इति सूत्रम्। प्राणभृज्जातिः इत्युक्तौ मृगाः, आश्वम्, अश्वस्य भावः अश्वस्य कर्मो वा आश्वम्, उष्ट्रस्य भावः उष्ट्रस्य कर्म वा औष्ट्रम्। औष्ट्रम् इति वद प्राणिभृज्जातिः। वयोवचनं, वयः, वयः यत्र उच्यते तत्रापि अवस्था, वयोवस्था, वयोवचनम् इत्युक्तौ वयोवस्था इति ग्राह्यं। वयोवस्था यत्र उच्यते तत्र अन् इति प्रत्ययः तत्र प्रवर्तते। कौमारं, कुमारस्य भावः कुमारस्य कर्म वा कौमारम्। कैशोरं, कौमारं, कौमार आचरेत् प्राज्ञः। कैशोरवयाः, पौगण्डवयाः। पौगण्डम् अनेन न सिद्ध्यति। पौगण्डे तु अण् इति प्रत्ययः, अत्र अण् इति प्रत्ययः चवर्गपञ्चमः। अण् इत्यते अन्ते, यद्यपि उभयत्र अण् इत्यत्र उभयत्र अकारः एव आदिमो वर्णः, तथापि अण् इत्यत्र चवर्गपञ्चमः ञकारः, अण् इत्यत्र टवर्गपञ्चमः नकारः। पौगण्डम् इति तु टवर्गपञ्चमीय नकारान्तेन प्रत्ययेन सिद्ध्यति। कैशोरं, कौमारम् इत्यादयः वयोवचनम् इत्यनेन ते एव अत्र गृह्यन्ते। अन् इति कश्चन प्रत्ययः प्राणभृत् जाति वयोवचन उद्गात्रादिभ्यः, उद्गात्रः औद्गात्रम् एवं भवति। तदर्थम् उदाहरणं किमपि न दत्तं, परन्तु वयं कौमारं, कैशोरम् इत्यादीनि उदाहरणानि वयमेव स्वयं स्वीकुर्मः। अन् इति कश्चन प्रत्ययः, सः अपि भावकर्मनिमित्तकः भवति, अत एव सः अत्र स्वीकृतः। अण् इत्यनेन हायणान्तयुवादिभ्योन् इति सूत्रम्। हायणान्तयुवादिभ्योन् इति सूत्रम्। हायणम् इत्युक्तौ वर्षमित्यर्थः। हायनान्तेभ्यः युवादिभ्यश्च षष्ट्यन्तेभ्यः शब्देभ्यः भावकर्मणोः अन् स्यात् इति सूत्रस्य अर्थः। तदर्थम् उदाहरणं प्रदत्तं द्वैहायणम् इति प्रदत्तम्। द्वैहायणम् इति, द्वैहायणं नाम कः अर्थः?
हायनं नाम संवत्सरम् इति वा अर्थः। हायनं संवत्सरः, हायनं नाम संवत्सरः। अयं शब्दः प्रायशः अस्माभिः नाम युष्माभिः ज्ञातः इत्यहं मन्ये। हायनम् इति द्वैहायनम् इति सिद्ध्यति। द्वैहायनं नाम किम् इत्युक्तौ नाम वयं यथा वदामः नाम वयः कः इति पृष्टे वयः किं नाम तव वयः किम् इति पृष्टे कश्चन एवं वदति, अहं 33 वयस्कः अस्मि इति। तथा सति कश्चन बालः अस्ति, तस्य वर्षद्वयमेव सञ्जातं, सः द्वैहायनः, अहं द्वैहायनोऽस्मि इति वक्तुं शक्यते। द्विहायनस्य द्वे हायने द्विहायनं, तस्य भावः द्वैहायनम्। द्विवर्ष द्विवर्षवयस्कभावः इत्युच्यते। द्विवर्षवयस्कभावः तदेव द्वैहायनम् इति। द्वैहायनं त्रैहायनम् इत्यादयः शब्दाः अस्मादेव सूत्रात् सिद्ध्यन्ति। हायणान्त युवादिभ्यः यौवनम् इति वदामः खलु। यौवनम् यौवनम् इत्यत्र अत्र उदाहरणं यौवन नाम यौवनशब्दः अत्र उदाहरणत्वेन न सङ्गृहीतः। तथापि यौवनशब्दः परिचितः नाम अस्माकं परिचयभूतः शब्दः, अत एव मया गृह्यते। यौवनं हायणान्त युवादिभ्यः अण् इत्यनेन द्वैहायनं यौवनम् इत्यादयः शब्दाः सिद्ध्यन्ति। अन् वुनि वुन् इति कश्चन प्रत्ययः। योपधा गुरूपोत्तमात् वुन् इति सूत्रम्। अत्र वुन् प्रत्ययः स्वीकृतः, परन्तु तदर्थम् उदाहरणं किमपि न दत्तम्। योपधात् गुरूपोत्तमात् वुञ् इति। यकारः उपधा वर्णः यस्य भवति, तस्मात् गुरूपोत्तमात् वुन्। उपधा वर्णः इत्युक्तौ अन्तात् पूर्वतरौ वर्णः उपधा वर्णः। यः अन्तिमः वर्णः भवति कस्यचन पदस्य, तस्य पूर्ववर्णः स एव उपधावर्णः। सेकेंड लास्ट इत्युच्यते खलु, तदेव उपधावर्णः। गुरु उपोत्तः, उपोत्तः इत्युक्तौ स्वरवर्णः स एव उपात्तः। तत्र वैलक्षण्यं किञ्चन भवति। तथा सति तत्र नाम वुन् प्रत्ययः भवति इति सूत्रस्य अर्थः। योपधात् खलु, योपधात्। उपोत्तः इत्युक्तौ उपधा उपोत्त इत्यनयोर्मध्ये, उपोत्तम इत्यनयोर्मध्ये वैलक्षण्यं किम् इत्युक्तौ, उपधा इत्युक्तौ यः कोऽपि वर्णः, सः व्यञ्जनवर्णो वा भवतु स्वरवर्णो वा भवतु, सः गृह्यते। उपोत्तमः उपोत्तमः वर्णः इत्युक्तौ स्वराक्षराण्येव अत्र गृह्यन्ते। तत्रापि स्वराक्षराणां गुरुत्वं तत्र भवति, अत एव गुरूपोत्तमात् इत्युक्तम्। तस्मात् वुन् भवति, वुन् प्रत्ययः भवति इति सूत्रस्य अर्थः। योपधात् गुरूपोत्तमात् प्रातिपदिकात् षष्ट्यन्तात् भावकर्मणोः वुन् वुन् प्रत्ययः भवति, वुन् स्यात् इति सूत्रस्य अर्थः। रामणीयकं, रमणीयशब्दात् रामणीयकम् इति भवति। अत्र पश्यन्तु, रामणीयक यकारः
अन्ते यकारः श्रूयते, ककारः श्रूयते, रामणीयकम् इत्यत्र ककारात् प्राग्वर्ति वर्णः भवति यकारः, योपधः, अतः रामणीयकम् इति सिद्ध्यति। आभिधानीयकम् इति अन्यद् उदाहरणं प्रदत्तम्। अस्तु, अत्र रामणीयकमपि नास्ति, आभिधानीयकमपि नास्ति, साहाय्यम्। तत्र वार्तिकं किमपि स्वीकृतं, सहायाद्वा इति। साहाय्यं साहाय्यकम् अयं शब्दः अस्माकं परिचयभूतः खलु। वुन् प्रत्ययस्य वुन् प्रत्ययात् निष्पन्नं पदं रामणीयकम् आभिधानीयकं तत्र उदाहरणं प्रदत्तं, परन्तु रामणीयकं वा तत्र आभिधानीयकं वा शब्दाः अस्माकं परिचयभूताः न। साहाय्यं साहाय्यं सहायः सहायाद्वा इत्यनेन साहाय्यम् इति लभ्यते, अनेन वार्तिकेन लभ्यते। अतः साहाय्यम् इत्यत्र अन्ते वुन् प्रत्ययः भवति, वुन् प्रत्ययात् निष्पद्यते अयं शब्दः इति ज्ञायते। एवं तदनन्तरं छ इति कश्चन अन्ते अयं प्रत्ययः प्रयुक्तः। होत्राभ्यश्चः इति सूत्रम्, होत्राभ्यश्चः इति सूत्रम्। अन्ते छ प्रत्ययः श्रूयते, सः छ प्रत्ययः भावकर्मार्थ विधायकः छ प्रत्ययः। होत्राभ्यश्चः इति। होत्रा शब्दः ऋत्विग्वाची, ऋत्विजः वर्तन्ते खलु यागे, यागशाले, तत्र यज्ञकर्तारः भवन्ति, ते एव ऋत्विक् इत्युच्यते, तेषां कर्म एव आर्तिज्यम् इत्यपि उच्यते। होत्राभ्यः छः इति सूत्रस्य अर्थः। अर्थात् ऋत्विग् ऋत्विग् विशेषवाचिभ्यः षष्ठन्तेभ्यः छः स्यात्, भावकर्मणोः छः सूत्रस्य अर्थः। तदर्थम् उदाहरणं प्रदत्तम्, अच्छावाकीयम् उदाहरणे एव प्रदत्तम् अस्माकं श्रीचरणैः। तत्रापि नाम सिद्धान्तकौमुद्यामपि इदमेव उदाहरणं प्रदत्तम्। अत्र श्रीचरणानां श्लोकेपि तदेव उदाहरणम्। अच्छावाकीयम्, अच्छावाकीयम् इति तु छप्रत्यगान्तेन निष्पन्नं पदमिदम्। अच्छावाकः इति कश्चन ऋत्विग्भेदः। सः नाम प्रायशः चत्वारो ऋत्विजाः अस्माभिः ज्ञाताः, होता, अध्वर्यु, उद्गाता, ब्रह्मा इति खलु। तत्र अच्छावाकः इत्युक्तौ सः हौत्रं कर्म यः करोति होता, तस्य साहाय्यकः अच्छावाकः इत्युच्यते। नाम पश्वालभनं क्रियमाणे, पश्वालभनं तत्र नाम यागे पश्वालभनं भवत्येव, तत्र प्रधानतया होतारः भवन्ति। होता इत्युक्तौ यः देवतान् आह्वयति स एव होता। प्रायशः होतारः ऋग्वेदिनः एव भवेयुः प्रायशः। तेषां होतॄणां सहायकः कश्चन, तादृशं सहायं कर्म यः करोति सः अच्छावाकः, तस्य भावः तस्य कर्म वा अच्छावाकीयम् इति भवेत्। यथा आग्नेयद्रः, मैत्रावरुणः अच्छावाकः इति होतुः साहाय्यभूताः। नाम आग्नेयद्रः इति कश्चन न, अग्निः ध्रियते येन सह स एव आग्नेयद्रः। तत्र कश्चन कस्मिंश्चित् प्रदेशे नाम अग्निः तत्र उपस्थापितो भवेत्, तमग्निं यः रक्षति सः अग्निद्रः, तदेव आग्निद्रशाला इत्यपि उच्यते। नाम यागशाला यदि नाम युष्माभिः प्रविश्यते चेत् तत्र इदं सर्वं ज्ञायते। अत एव अच्छावाकीयम् इत्युक्तौ अच्छावाकः इति कश्चन होतुः सहायकः यागे, तस्य कर्म अच्छावाकीयम्। अच्छम् इत्युक्तौ निर्मलम् इत्यर्थः। निर्मलं वक्ति, सर्वं मन्त्रं निर्मलं यथोक्तं यथोच्चारणं वक्ति इति अच्छावाकः। वक्ति इत्युक्तौ वक्ति इत्युक्तौ शंसति, वदति इत्यर्थः। अत एव अच्छावाकः। नाम हिन्दी मध्ये अपि बहु अच्छा इत्युच्यते खलु, संस्कृते अच्छा,
इत्युक्तौ अत्र प्रकरणे अच्छम् इति शब्दः निर्बलम् इत्यस्मिन् अर्थे प्रयुज्यते। अत एव अच्छावाकः इत्युक्तौ सः होतुः साहाय्यभूतः। मैत्रावरुणः अच्छावाकः, एवम् आग्नेयद्रः, एवं नाम उत्गाता, प्रस्तोता, एते सर्वेपि ऋत्विजः इत्युच्यन्ते। यज्ञकर्तारः तावदेव, तेषां भेदाः बहवः सन्ति, परस्परं ते विरुध्यन्ते, परस्परं तेषां भेदाः अपि बहवः सन्ति, परन्तु सर्वे मिलित्वा नाम यागं कुर्वन्ति इत्याशयः। तेषु अच्छावाकः इति कश्चन, सः यत् कर्म करोति तदेव कर्म अच्छावाकीयम् इति, तस्य भावो वा अच्छावाकीयम् इत्येव वक्तुं शक्यते। अत एव होत्राभ्यश्चः इत्यनेन अच्छावाकीयम् इत्यागतम्। अतः हसनं शयितम् इत्यादि नाम प्रत्ययाः शब्दाः अस्माकं ज्ञातपूर्वाः। शुक्लत्वं शौक्ल्यम् इति कथं सिद्ध्यति? अयम् अंशस्त्यक्तः। शौक्ल्यम्, शौक्ल्यम् इत्यत्र शन् प्रत्ययः भवति, परन्तु अत्र शन् प्रत्ययः न लिखितः, परन्तु शौक्ल्यम् इति यदिदं नाम योऽयं शब्दः भवति सः शन् प्रत्ययान्तरेण निष्पन्नः। अतः वर्णदृढादिभ्यः शन् इति अपरं सूत्रं, तस्मात् शौक्ल्यम् इति सिद्ध्यति। वर्णवाचिभ्यः शब्देभ्यः षष्ठन्त्येभ्यः एवं दृढादिशब्देभ्यश्च भावकर्मणोः श्यन् स्यात् इति सूत्रस्य अर्थः। अत एव शौक्ल्यम्। शुक्लम् इत्युक्तौ वर्णः। शुक्लम् इत्युक्तौ कः वर्णः? शुभ्रवर्णः। शुभ्र शुभ्र एव शुभ्रवर्णः। शुभ्र शुभ्रवर्णः, श्वेतवर्णः, स एव। तस्य भावः तस्य कर्म वा शौक्ल्यम् इति। शुक्लत्वम् इत्यत्र तस्य भावस्त्वतलौ इति अपरं सूत्रम्। तस्य भावस्त्वतलौ, तस्य भावः, अत्रैव भावः इत्युक्तौ प्रकृतिजन्यबोधे प्रकारो भावः इत्युक्तम्। नाम काचन व्यक्तिः अस्माभिः दृश्यते, सा व्यक्तिः इयमेव इति कथं ज्ञायते? तस्य धर्मः यः भवति, विशेषणं, गुणः, धर्मः, विशेषणं यत्किमपि वा भवतु, तद् दृष्ट्वा इयं व्यक्तिः इदमेव इति ज्ञानं। यथा गां दृष्ट्वा गौः इति ज्ञानं भवति। तत्र किं दृष्टम् इत्युक्तौ गोत्वमेव दृष्टम्। तत्रापि शासनाधिपत्यम् इति नैयायिकानां मतम्। शासनाधिपत्यं तदेव गोत्वम् इत्युच्यते। तदेव सर्वत्र एवमेव। घटं दृष्ट्वा अयं घटः इति कथं वयं जानीमः? घटत्वं तत्र अस्माभिः दृष्टं, घटत्वात् वयं घटमिति जानीमः, अयं घटः इति वयं जानीमः। सर्वत्र एवमेव। व्यक्तिः एवं तस्य धर्मः उभयम् अस्माभिः दृश्यते। उभये यदि किञ्चन नष्टं स्यात् चेत् तर्हि तस्य ज्ञानम् अस्माकं सम्यक् न सम्पद्यते। धर्मोऽपि ज्ञातव्यः, व्यक्तिरपि ज्ञातव्या। तदर्थं तत्र शक्तिग्रहः अपेक्षते। शक्तिग्रहः इत्युच्यते, शास्त्रे शक्तिग्रहः इति भवति, सः तत्र अपेक्षते। नाम सिद्धान्तकौमुद्यां तत् संक्षिप्य लिखितं, बालमनोरमाकारैः विस्तृततया तत् सर्वं व्याख्यातम्। गोशब्दाद्धि व्यक्तिबोधे जायमाने गोत्वं विशेषत्वेन भासते। अयं गौः इति अयं शब्दः खलु, इयं गौः इति शब्दः। अधुना गौः अस्माभिः न दृश्यते, चक्षुषा न दृश्यते। इयं गौः इति कश्चन आगत्य एवं ब्रूते, इयं गौः इति कथं ज्ञायते? नाम इयं गौः इत्युच्यमाने अस्माकं हृदये गौरायाति। कथम् इत्युक्तौ व्यक्तिबोधे जायमाने गोत्वं विशेषणत्वेन भासते। गौः, इयं गौः इत्युक्तौ तत्र गोत्वम् अस्माभिः इतः प्राक् दृष्टं, तदेव अधुना अस्माकं हृदये भासते इत्युक्तम्। अत्र सिद्धान्तः न हि गोत्वं विहाय गोव्यक्तिषु गोशब्दस्य शक्तिग्रहः सम्भवति। यदि गोषु गोत्वं नास्ति चेत् इयं गौः इति कथं ज्ञायेत? न, इयमेव गौः, इयमेव धेनुः,
अयमेव घटः, इदमेव जलं, सर्वत्र एवमेव। या या व्यक्तयः अस्माभिः दरीदृश्यमानाः भवन्ति तासां सर्वासां व्यक्तीनां तत् विशेषणत्वेन यद अवभासो भवति तेनैव अस्माकं ताः सर्वापि व्यक्तयः ஞாயந்தே இல்லையா? நம்ம எந்த பதார்த்தத்தை பார்த்தாலும் அந்த பதார்த்தத்துக்கு ஒரு தர்மம் இருக்கு, அதையும் நம்ம சேர்த்துதான் பார்க்கிறோம். அந்த அதுதான் அதை வந்து ஸ்பெசிஃபை பண்ணி காட்டுறது. இல்லைன்னு சொன்னா எரும மாடை பார்த்துட்டு பசு மாடுன்னு சொல்லிடுவானோ இல்லையோ, ஆமையை பார்த்துட்டு முயல்னு சொல்லலாம், முயலை பார்த்துட்டு ஆமைன்னு சொல்லலாம், வெறும் புழுவை பார்த்துட்டு பாம்புன்னு சொல்லலாம், பாம்பை பார்த்துட்டு புழுன்னு சொல்லலாம். ஒவ்வொன்றுத்துக்கு தனியான லட்சணங்கள்லாம் தனித்தனி தர்மங்கள் இருக்கு. அந்த தர்மத்தினாலதான் நமக்கு வந்து அந்த விஷயங்கள் தெரியுது இல்லையா? அதனால தஸ்ய பாவகான்னா பிரகிருதி ஜன்ய போதே பிரகாரோ பாவா. பிரகிருத்தினா நம்ம व्यक्तिன்னு வச்சுக்கணும். அந்த போதம் நமக்கு, அந்த ஞானம் நமக்கு ஏற்படும் பொழுது அதுக்கு ரொம்ப உபயோகமா இருக்கிறது தான் இந்த பாவம். அதுதான் கோத்வம். இப்ப சுக்லத்வம் இत्यत्र शुक्ल वर्णः शुक्ले शुक्लत्वं भवति, शुक्लस्य शुक्लत्वम् इति वक्तुं शक्यते। शुक्ले घटे घटता घटत्वं, घटस्य घटत्वम् इति तस्य भावः त्वतलौ त्वम् इति शुक्लत्वं पटत्वं घटत्वम् इति त्वप्रत्ययान्ताः शब्दाः ये भवन्ति ते सर्वेपि नपुंसकाः एव, क्लीबान्तः एव भवेयुः, सर्वदा क्लीबान्तः एव। शुक्लत्वं घटत्वं, शुक्लत्वः घटत्वः इति नैव कदापि पुंस्त्वे तेषां प्रयोगः नैव कदापि सम्भवति। शुक्लत्वं घटत्वं पटत्वं मृदुत्वं कठिनत्वं उष्णत्वं शीतत्वं सर्वत्र क्लीबान्तः एव एते सर्वेपि शब्दाः। तल् प्रत्ययान्ताः शब्दाः सर्वे कस्मिन् लिङ्गे प्रयुज्यन्ते जानन्ति वा? मया पाठितं, स्मरन्ति वा? तल् प्रत्ययान्ताः शब्दाः स्त्री प्रत्यय देवतास्तल् उक्तं खलु, अतः तल् इत्युक्तौ देवता, पटता घटता शुक्लता सख्यता ईशिता वशिता इत्यादि सर्वत्र एते सर्वेपि शब्दाः तल् प्रत्ययान्ताः सर्वेपि शब्दाः स्त्रीलिङ्गे एव प्रयुज्यन्ते। त्वप्रत्ययान्ताः सर्वेपि शब्दाः क्लीबान्ताः एव भवेयुः इति सूत्रस्य अर्थः। तस्य भावः तस्य भावस्त्वतलौ इति सूत्रात् शुक्लत्वम् इति सिद्ध्यति। शौक्ल्यम् इति तु वर्णदृढादिभ्यः श्यन् इत्यनेन सिद्ध्यति। हसनं शयितं शुक्लत्वं शौक्ल्यं स्थेयं सख्यं कापेयम् आधिपत्यम् औष्ठ्यमपि तत्र शरीर अवयवत्वात्, ओष्ठम् इत्युक्तौ शरीरावयवः, शरीरावयवत्वात् यत् प्रत्ययः तदनन्तरं शन् प्रत्ययः भवति इत्यहं मन्ये। शरीरावयवाच्च इति सूत्रम् अस्माभिः इतः पूर्वं कुत्रापि नाम पठितम् इत्यहं मन्ये। शरीरावयवाच्च इति सूत्रम्। औष्ठ्यम् इत्युक्तौ यत् शरीरावयवात् इत्यनेन यत् प्रत्ययः, एवं पुनः स्वार्थे अन् प्रयुज्यते, अन् प्रत्ययः भवति, अनेन औष्ठ्यम् इति रूपसिद्धिः भवति। औष्ठ्यम् अतः सर्वं साधु निरूपितम् इत्यहं मन्ये। पितापुत्रकम्, पितापुत्रकम् इत्ययम् अंशः विचारणीयः, अहं कालान्तरे विचार्य अहं वक्ष्यामि। पितापुत्रकम् इदमपि नपुंसकलिङ्गे एव नाम प्रयुज्यते, परन्तु नाम कश्चन विचारः अत्र करणीयः, अहं कालान्तरे वक्ष्यामि कथम् अयं शब्दः निष्पद्यते इति। अच्छावाक्यम् इत्यादयः। अकारान्तः ज्ञानशब्दः, इकारान्तः शुचिशब्दः, उकारान्तः स्वादुशब्दः, ऋकारान्तः कर्तृशब्दः। अस्तु महोदय अत्र उच्चारणविषये किञ्चित् क्लेशः, मम संशयः अस्ति। ऐ अन्
तदनन्तरं किम् अस्ति अत्र उञि उञि इच्छापूर्वक उञ् प्रत्ययः हा? उय् उ ङि तत्र वकारः अस्ति खलु वुञ् वकारः वुञ् वुञ् उय् ओके उञ् किञ्चित् क्लेशः उच्चारणे एवमेव। वुञ् तत्र इति ओ तदेव उपधावर्णः तदेव रामणीयकं एवं तदेव तदेव उदाहरणं रामणीयकम् आविधानीयकम् एते सर्वेपि वुञ् प्रत्ययान्ताः उङ् उङ् प्रत्यय योपधात् गुरूपोत्तमात् वुञ् इति सूत्रम् हम्म। व्याकरणं तथैव भवति। अहम् उण् इति लिखितवती तदनन्तरं किमस्ति तत्र उण् नास्ति भवान् किं वदति इति चिन्तितवती उञि उञि इति भवति तत्र वुञ् इत्येव तत्र नाम वुञि इति सप्तम्यन्तं पदं वुञ् इत्युक्तौ प्रथमान्तं पदं तावदेव ओ एवं वा धन्यवादः तावदेव सप्तम्यन्ते प्रयुक्तं तावदेव। नाम अत्र इतोपि बहूनि सूत्राणि भवन्ति एवञ्च तेन बहवः शब्दाः निष्पद्यन्ते बहूनि रूपाण्यपि भवन्ति परन्तु प्रायशः अत्र नाम तस्य प्रत्ययस्य परिचयार्थमेव कानिचनैव सूत्राणि मया स्वीकृतानि हा? अतः एतान्येव सूत्राणि भवन्ति एतैरेव सूत्रैः इमे शब्दाः निष्पद्यन्ते इति न मन्तव्यम् एकः शब्दः नैकेन सूत्रेण न एकेन सूत्रेण निष्पद्यते एकस्यैव शब्दस्य बहूनि सूत्राणि अपेक्षन्ते व्याकरणधिया व्याकरणशास्त्रधिया बहूनां सूत्राणाम् अपेक्षत्वं भवति अतः अत्र परिचयः एव मया प्रदीयते आचार्यवर्येरपि परिचयः एव अत्र प्रदत्तः भावकर्मनिमित्तक यत् भावकर्मार्थप्रकरणम् इति किञ्चन प्रकरणं तस्मिन् प्रकरणे इमानि सूत्राणि प्रायशः पठितानि भवन्ति अतः प्रायशः इमानि नाम इमे प्रत्ययाः सर्वेपि नाम क्लीबान्ते एव प्रयुज्यन्ते क्लीबान्ताः एव भवेयुः अतः तेषां ग्रहणम् अतः यत् इत्युक्तौ क्लीबे एव भाव्यम् इति न नियमः यत् शब्दः पुल्लिङ्गेऽपि यत् प्रत्ययः पुल्लिङ्गेऽपि भवति कदाचित् शरीरावयवात् इत्यत्र अतः एवं तत्र भेदः महान् भवति प्रायशः अत्र उदाहृतानां शब्दानाम् अन्ते इमे एव प्रत्ययाः श्रूयन्ते इत्यनेन इमे प्रत्ययाः अत्र सङ्गृहीताः महोदय अत्र शब्द श्यन् प्रत्यय अन् द्वयमपि समानं वा भिन्नं वा भिन्न भिन्नमेव अर्थः भिन्नमेव परन्तु परन्तु अत्र तत्र श्यन् नास्ति खलु शन् नाम शन् इत्यस्य उदाहरणमेव तत्र नाम शौक्ल्यं तत्र शौक्ल्यम् इत्युक्तौ श्यन् प्रत्ययान्तेन निष्पन्नं पदमिदं परन्तु शन् इति प्रत्ययः अत्र न लिखितः यत् या ढक् इत्यस्मिन् प्रकरणे शन् इति प्रत्ययः न लिखितः परन्तु अत्र उदाहरणं प्रदत्तम् अत एव उदाहरणार्थम् अहं सूत्रमपि स्वीकृतवान् वर्णदृढादिभ्यः शन् इति सूत्रं तत्र नाम सूत्र एव सिद्धान्तकौमुदीकारैः भट्टोजिदीक्षितवर्यैः तत्र इदमेव उदाहरणं तत्रापि प्रदत्तं शौक्ल्यम् इत्येव प्रदत्तं तैरेव प्रदत्तं भवति आधिपत्यम् अपि श्यन् इति आधिपत्यमपि शन्येव न तु आन् तत्र नाम आधिपत्यम् इत्यत्र यकं बाधित्वा तत्र शन् प्रवर्तते यक् प्रत्ययबाधकं भवति तत्र गुणवचन ब्राह्मणादिभ्यः कर्मणि च इत्यनेन आधिपत्यम् इति सिद्ध्यति यकं बाधित्वा यतोहि पतिशब्दः आगतः अतः पतिशब्दः अन्ते येषां शब्दानां विधीयते तत्र यक् भवति इति सूत्रस्य आशयः तस्य बाधात्वेन इदं सूत्रम् अत्र अधुना प्रवृत्तम् गुणवचन ब्राह्मणादिभ्यः कर्मणि च इत्यनेन अतः आधिपत्यम् इत्यत्र शन् एव आधिपत्यं शौक्ल्यम् इति शन् प्रत्ययस्य उदाहरणम् उदाहरणद्वयं तत्र दत्तमस्ति एवम् तत् स्वयमेव यूयमेव लिख्यते एतत् सर्वं नाम
एवमेव लिखित यथा अत्र यत् प्रत्ययः तस्य उदाहरणं किं, षण् प्रत्ययः तस्य उदाहरणं किम्, एवञ्च ढक् प्रत्ययः कः तस्य उदाहरणं किम् इति स्वयमेव स्वकीये पुस्तके यूयमेव लिखति। एतावता अहम् अस्तु उपसंहरामि। महोदय। हरे रामेति कृष्णेति नाम संकीर्तनं सदा लोकक्षेमाय गुरुवन्तं प्रेमिकं सद्गुरुं भजे। राधे कृष्ण। ராதே கிருஷ்ணா, கொஞ்சம் தன்யவாதாக. உடம்பு முடியல, அதனால கொஞ்சம் வாய்ஸ் ஒரு மாதிரி இருக்கும். ஃபீவர். சம்யக் சம்யக் ஏவ